श्रीजगन्नाथसहस्रनामस्तोत्रम्। श्रीजगन्नाथाय नमो नमः। युधिष्ठिर उवाच यस्य प्रसादतं सर्वं यस्तु विष्णुपरायणः यस्तु धाता विधाता च यस्य सतं परो भवेत् यस्य मायामयं जालं त्रैलोक्यं सचराचरं मर्त्याश्च मृगतृष्णायां भ्रामयत्यपि केवलम् नमाम्यहं जगत्प्रीत्या नमामि च जगत्पतेः बृहत्या कथितं यच्च तन्मे कथय सम्प्रतम्। भीष्म उवाच युधिष्ठिर महाबाहो कथयामि शृणुष्व मे जगन्नाथस्य नामानि पवित्राणि शुभानि च मायया यस्य संसारो व्यापृतः सचराचरः यस्य प्रसादाच्च ब्रह्माण्डं सृष्ट्वा पाति च सर्वदा ब्रह्मादिदश दिक्पालान् माया विमोहयत् खलु यस्य चेष्टा वरोहश्च ब्रह्माण्डखण्डगोचरः दयवाममताजस्य सर्वभूतेषु सर्वगः सत्यधर्मविभुस्तस्य जगन्नाथस्य सर्वतः कथयामि सहस्राणि नामानि तव चानघ। अथ श्रीजगन्नाथस्य सहस्रनामस्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः। श्रीजगन्नाथ देवता